चरित्रायाग्निः अग्निस्त्वा त्वाभि अभिपातो पातु मह्या मह्या स्वस्त्या स्वस्त्या छर्दिशा छर्दिशा शन्तमेन शन्तमेन तया शन्तमेनेति शन्तमेन तया देवतया देवतयाङ्गिरस्वत् अंगिरस्वध्रुवा ध्रुवा सीदा सीदेति सीदा काण्डात् काण्डात् प्ररोहन्ति काण्डात् काण्डादिति काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः प्ररोहन्तीति प्ररोहन्ति परुषः परुषः परि परुषः परुष इति परुषः परुषः परीति परि येवानः नो दूर्वे दूर्वे प्रतनो तनु सहस्रेण सहस्रेण शतेन शतेन च चेति च या शतेन शतेन प्रतनोषि प्रतनोषि सहस्रेण प्रतनोषीति प्रतनोषि सहस्रेण विरोहसि विरोहसीति विरोहसि तस्यास्ते ते देवी देवीष्टके इष्टके विधेम विधेम हविषा हविषा वयम् वयमिति वयम् अषाढासि असि सहमाना सहमाना सहस्वा सहस्वारादीः अरादीः सहस्वा सहस्वारादीयतः अरादीयतः सहस्वा सहस्वपृतनाः पृतनाः सहस्वा सहस्वपृतन्यतः पृतन्यत इति पृतन्यतः सहस्रवीर्यासि सहस्रवीर्येति सहस्रवीर्या असि सा मा जिन्वा जिन्वेति जिन्वा मधुवाताः वातार्तायते अर्तायते मधु अर्तायत इत्युर्तायते मधुक्षरन्ति क्षरन्ति सिन्धवः सिन्धव इति सिन्धवः माध्वीर्नः नः सन्तु सन्तोषधीः ओषधीरित्योषधीः मधुनक्तम् नक्तमुत उतोषसि उषसि मधुमत् मधुमत्पार्थिवम् मधुमदिति मधुमत् पार्थिवगोरजः रज इति रजः मधुद्योः द्योरस्तु अस्तु नः नः पिता पितेति पिता मधुमान्नः मधुमानिति मधुमानो नो वनस्पतिः वनस्पतिर्मधुमान् मधुमागो अस्तु मधुमानिति मधुमानो अस्तु सूर्यः सूर्य इति सूर्यः माध्वीर्गावः गावो भवन्तु भवन्तु नः न इति नः महीद्यौः द्यौः पृथिवी पृथिवी च नः न इमं यज्ञम् यज्ञम् मिमिक्षताम् मिमिक्षतामिति मिमिक्षताम् पिबृतान्नः नो भरीमभिः भरीमभिरिति भरीमाभिः तद्विष्णोः विष्णोः परमम् परमम् पदम् पदगो सदा
पश्यन्ति पश्यन्ति सूरयः सूरय इति सूरयः दिवीव इव चक्षुः चक्षुराततम् आततमित्याततम् ध्रुवासि असि पृथिवी पृथिवी सहस्व सहस्वपृतन्यतः पृतन्यतरिति पृतन्यतः स्यूता देवेभिः देवेभिरमृतेन अमृतेन आगाः अगादित्यगाः यास्ते ते अग्ने अग्ने सूर्ये सूर्ये रुचः रुच उद्यतः उद्यतो दिवम् उद्यत इत्युतो यतः दिवमातन्वन्ति आतन्वन्ति रश्मिभिः आतन्वन्तीत्यातन्वन्ति रश्मिभिरिति रश्मिभिः याभिः सर्वाभिः सर्वाभिरुचे रुचे जनाय जनाय नः नस्कृधि कृधीति कृधि यावः वो देवाः देवाः सूर्ये सूर्ये रुचः रुचो गोषु गोष्वश्वेषु अश्वेषु याः या रुचः रुचरिति रुचः इन्द्राग्नीताभिः इन्द्राग्नीन्द्र अग्नि ताभिः सर्वाभिः सर्वाभिरुचम् रुचन्नः नो धत्त धत्त बृहस्पते बृहस्पत इति बृहस्पते विराट् ज्योतिः विराडिति विराट् ज्योतिरधारयत् अधारयत् सम्राट् सम्राट् ज्योतिः सम्राडिति सम्राट् ज्योतिरधारयत् अधारयत् स्वराट् स्वराट् ज्योतिः स्वराडिति स्वराट् ज्योतिरधारयत् अधारयदित्यधारयत् अग्ने युक्ष्वा युक्ष्वा हि ये तव तवाश्वासः रथिरिव इवेतीव निहोता होता पूर्व्यः पूर्व्यः सदः सद इति सदः द्रप्सश्च स्कन्द च स्कन्द पृथिवीम् पृथिवीमनो अनुद्याम् यामिमम् इमम् च योनिम् योनिमनो अनुयः यश्च च पूर्वः पूर्व इति पूर्वः तृतीयम् योनिम् योनिमनो अनुसञ्चरन्तम् सञ्चरन्तम् द्रप्सम् सञ्चरन्तमिति सञ्चरन्तम् द्रप्सम् जुहोमि जुहोम्यनो अनुसप्त सप्तहोत्राः होत्रा इति होत्राः अभूदिदम् इदम् विश्वस्य विश्वस्य भुवनस्य भुवनस्य वाजिनम् वाजिनमग्नेः अग्नेर्वैश्वानरस्य वैश्वानरस्य च चेति च अग्निर्ज्योतिषा ज्योतिषा ज्योतिष्मान् ज्योतिष्मान् रुक्मः रुक्मो वर्चसा वर्चसा वर्चस्वान् वर्चस्वानिति वर्चस्वान् रुचे त्वा त्वा रुचे रुचे त्वा त्वासम् समित् इत्स्रवन्ति स्रवन्ति सरितः सरितो न धेनाः धेना इति धेनाः अन्तर्हृ
हृदा हृदा मनसा मनसा पूयमानाः पूयमानानिति पूयमानाः घृतस्य धाराः धारा अभि चाकशीमि चाकशीमीति चाकशीमि हिरण्ययो वेतसः वेतसो मध्ये मध्य आसामित्यासाम् तस्मिन् सुपर्णः सुपर्णो मधुकृत् सुपर्ण इति सुपर्णः मधुकृत्कुलायी मधुकृतिति मधुकृत् कुलायी भजन् भजन्नास्ते आस्ते मधु मधुदेवताभ्यः देवताभ्य इति देवताभ्यः तस्यासते आसते हरयः हरयः सप्त सप्त तीरे तीरे स्वधाम् स्वधाम् दुहानाः स्वधामिति स्वाधाम् दुहाना अमृतस्य अमृतस्य धाराम् धारामिति धाराम् आदित्यम् गर्भम् गर्भम् पयसा पयसा समञ्जन् समञ्जन् सहस्रस्य समञ्जन्निति समञ्जन् सहस्रस्य प्रतिमाम् प्रतिमाम् विश्वरूपम् प्रतिमामिति प्रतिमाम् विश्वरूपमिति विश्वरूपम् परिवृन्धि वृन्धि हरसा हरसा अभिवृक्षः वृक्षः शतायुषम् शतायुषम् गृह्णि शतायुषमिति शता आयुषम् गृह्णि चीयमानः चीयमान इति चीयमानः इमम् मा हिगोंसेः हिगोंसेर्द्विपादम् द्विपादम् पशूनाम् द्विपादमिति द्विपादम् पशूनागो सहस्राक्ष सहस्राक्षमेधे सहस्राक्षेति सहस्राक्ष मेध आचीयमानः चीयमान इति चीयमानः मयुमारण्यम् आरण्यमनो अनुते ते दिशामि दिशामि तेन तेन चिन्वानः चिन्वानस्तनुवः तनुभोनि निषीद सीदेति सीद वातस्य ध्राजिम् ध्राजिम् वरुणस्य वरुणस्य नाभिम् नाभिमश्वम् अश्वम् जिज्ञानम् जिज्ञानको शरीरस्य शरीरस्य मध्ये मध्य इति मध्ये शिशुन्नदीनाम् नदीनागो हरिम् हरिमद्रिबुद्धम् अद्रिबुद्धमग्ने अद्रिबुद्धमित्यद्रिबुद्धम् अग्ने मा हिगोंसेः हिगोंसेः परमे परमे व्योमन् व्योमन्निति व्योमन् इमम् मा हिगोंसेः हिगोंसेरेकशफम् एकशफम् पशूनाम् एकशफमित्येकाशफम् पशूनाम् कनिक्रदम् कनिक्रदम् वाजिनम् वाजिनम् वाजिनेषु वाजिनेष्विति वाजिनेषु गौरमारण्यम् आरण्यमनो अनुते ते दिशामि दिशामि तेन तेन चिन्वानः चिन्वानस्तनुवः तनुभोनि निषीद सीदेति सीद अजस्रमिन्दुम् इन्दुमरुषम् अरुषम् भुरण्युम् भुरण्युमग्निम् अग्निमीडे ईडे
पूर्वचित्तौ पूर्वचित्तौ नमोभिः पूर्वचित्ताविति पूर्वचित्तौ नमोभिरिति नमः सपर्वभिः पर्वभिर्ऋतुषः पर्वभिरिति पर्वभिः ऋतुषः कल्पमानः ऋतुष इत्युतुषः कल्पमानो गान्मा हि गोधीः अदितिम् विराजमिति हिमगो समुद्रम् समुद्रगो शतधारम् शतधारमुत्सम् शतधारमिति शतधारम् उत्सम् यच्यमानम् भुवनस्य यच्यमानमिति अच्यमानम् भुवनस्य मध्ये मध्यगिति मध्ये घृतम् दुहानामदितिम् जनायाग्ने मा हिगोसेः परमे व्योमन्निति ओमन् गभयमारण्यम् आरण्यमनु अनुते ते दिशामि तेन चिन्वानस्तनुवः तनुभोनि निषीदा सीदेति सीदा वरोन्द्वष्टुः वरुणस्य नाभिमविम् जज्ञानागो रजसः परस्मादिति परस्माद् महीगो साहस्रीमसुरस्य मायाग्ने हिगोसेः परमे व्योमन्निति ओमन् इमामोर्नायुम् वरुणस्य मायात्वजम् पशूनाम् द्विपदाम् द्विपदामिति द्विपदाम् चतुष्पदामिति चतुःपदाम् त्वष्टुः प्रजानाम् प्रजानामिति प्रथमम् जनित्रमग्ने मा हिगोसेः परमे व्योमन्निति ओमन् उष्ट्रमारण्यम् आरण्यमनु अनुते ते दिशामि तेन चिन्वानस्तनुवः तनुभोनि निषीदा सीदेति सीदा यो अग्निरग्नेः अग्नेस्तपसः तपसोऽधि अधिजातः जातः शोचात् पृथिव्या उत वा दिवः दिवस्परि येन प्रजा विश्वकर्मा प्रजा इति प्राजाः विश्वकर्मा व्यानट् विश्वकर्मेति विश्वकर्मा व्यानट्तम् व्यानटिति आनट् तमग्ने हेडः परिते
ते वृणक्तु वृणक्विति वृणक्तु अजाहि ह्यग्नेः अग्नेरजनिष्टा अजनिष्टगर्भात् गर्भात् सा वै वा अपश्यज्जनितारम् जनितारमग्रे अग्रजित्यग्रे तया रोहमायन् उपमेध्यासः मेध्यासस्तया तया देवतामग्रे आयन्नित्यायन् शरभमारण्यमनो अनुते ते दिशामि तेन चिन्वानस्तनुवः तनुभोनि निषीदा सीदेति सीदा इन्द्राग्निरोचना इन्द्राग्नीन्द्राग्नि रोचना दिवः परिवाजेषु भूषथः भूषथमिति भूषथः चेति प्रवीर्यम् वीर्यमिति वीर्यम् ृत्रमुत उत सनोति वाजमिन्द्रायः यो अग्नि सहुरी अग्नीत्यग्नि सहुरी सपर्यादिति सपर्याद् वसव्यस्य भूरेः सहस्तमा सहस्तमेति सहस्तमा सहसा वाजयन्तेति वाजयन्ता चरुषणिभ्यः प्रतना चरुषणिभ्यजिति चरुषणीभ्यः प्रतना हवेषु पृथिव्या रिरिचाथे दिवः रिरिचाथे इति रिरिचाथे दिवश्च चेति च प्रसिन्धुभ्यः सिन्धुभ्य इति सिन्धुभ्यः प्रगिरिभ्यः गिरिभ्यो महित्वा गिरिभ्य इति गिरिभ्यः महित्वा महित्वेति महित्वा इन्द्राग्नी विश्वा अग्नि विश्वा भुवनादि अन्येत्यन्या मरुतो यस्य हि क्षये पाथा दिवः दिवो विमहसः इति विमहसः स सुगोपातमो जनः सुगोपातमगिति सुगोपातमः जनरिति जनः यज्ञैर्वा यज्ञवाहसः यज्ञवाहसो विप्रस्य यज्ञवाहस इति यज्ञवाहसः विप्रस्य मदीनामिति मदीनाम् मरुतः शृणुता हवमिति हवम् श्रियसेगम् कम् भानुभिः भानुभिरिति भानुभिः मिमिक्षिरे ते रश्मिभिस्ते रश्मिभिरिति रश्मिभिः अर्क्वभिः सुखादयः अर्क्वभिरित्युक्वाभिः सुख
सुखादय इति सुखादयः ते वाशीमन्तः वाशीमन्त इष्मिणः वाशीमन्त इति वाशीमन्तः इष्मिणो अभीरवः अभीरवो विद्रे विद्रे प्रियस्य प्रियस्य मारुतस्य मारुतस्य धाम्नः धाम्न इति धाम्नः अवते ते हेडः हेड उदुत्तमम् उत्तममित्युत्तमम् कल्याणः नश्चित्रः चित्र आभुवत् भुवदूती ऊती सदा वृथः सखा सदा वृथरिति सदा वृथः सखेति सखा कया शतिष्ठया शतिष्ठया वृता वृतेति वृता को अद्य अद्य युङ्क्ते युङ्क्ते धुरि धुरिकाः गा रथस्य शिमीवतः शिमीवतो भामिनः भामिनो दुर्हृणायोन् दुर्हृणायोनिति दुर्हृणायोन् आसन्निशोन् हृत्स्वसः आसन्निशोरित्यासन्न इशोन् हृत्स्वसो मयोभून् हृत्स्वस इति हृत्सो हसः मयोभून्यः मयोभूनिति मयः भून् येषाम् भृत्याम् रणधत्सः स जीवात् जीवादिति जीवात् अग्ने नया आदेवानाम् देवानागोषम् शन्नः नो भवन्तु भवन्तु वाजे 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 वाजलिति वाजे वाजे अप्स्वग्ने अप्सित्यपूसो अग्ने सधिः सधिस्तव तपसः सौषधीः ओषधीरनो अनुरुध्यसे रुध्यसरिति रुध्यसे गर्भे सन् सञ्जायसे जायसे पुनः पुनरिति पुनः वृषा सोम सोमद्युमा द्युमागो असि द्युमानिति द्युमान् असि वृषा वृषा देव देववृषव्रतः वृषव्रत इति वृषाव्रतः वृषा धर्माणि धर्माणि दधिषे दधिषदिति दधिषे इमम् मे वरुण वरुण तत् तत्त्वा त्वायामि यामि त्वन्नः नो अग्ने अग्ने सह सत्वम् त्वन्नः नो अग्ने अग्न इत्यग्ने अपान्त्वा त्वेमन् एवम् साधयामि साधयाम्यपाम् अपान्त्वा त्वोत्मन् ओत्मन् साधयामि साधयाम्यपाम् अपान्त्वा त्वा भस्मन् भस्मन् साधयामि साधयाम्यपाम् अपान्त्वा त्वा ज्योतिषि ज्योतिषि साधयामि साधयाम्यपाम् अपान्त्वा त्वायने अयने साधयामि साधयाम्यर्णवे अर्णवे सदने सदने सीला सीद समुद्रे समुद्रे सदने सदने सीदा सीद सलिले सलिले सदने सदने सीदा सीदापाम् अपाङ्क्षये क्षये सीदा सीदापाम् अपागो सधिषि सधिषि सीदा सीदापाम् अपान्त्वा त्वा सदने सदने साधयामि
सादयाम्यपाम् अपाम् त्वा सधस्थे सादयामि सधस्थलिति सधास्थे सादयाम्यपाम् अपाम् त्वा पुरीशे सादयामि सादयाम्यपाम् अपाम् त्वा योनौ सादयाम्यपाम् अपाम् त्वा पाथसि सादयामि गायत्री छन्दः त्रिष्टुप्छन्दः छन्दो जगति छन्दः छन्दोऽनुष्टुप् अनुष्टुप्छन्दः अनुष्टुपित्यनोऽस्तुप् छन्दः पङ्क्तिश्छन्दः छन्द इति छन्दः अयम् पुरो भुवः भुवस्तस्य प्राणो भौवायनः प्राण इति प्राणः भौवायनो वसन्तः प्राणायनः प्राणायनो गायत्री वासन्ती गायत्र्यै गायत्रादुपागुंशुः उपागुंशुरित्युपागुंशोः उपागुंशोस्त्रिवृत् उपागुंशोरित्युपागुंशोः त्रिवृत्तः त्रिवृदिति त्रिवृतो रथन्तरम् त्रिवृत इति त्रिवृतः रथन्तरगो रथन्तरात् रथन्तरमिति रथन्तरम् रथन्तराद्वसिष्ठः रथन्तरादिति रथन्तरात् वसिष्ठर्षिः प्रजापतिगृहीतया त्वया प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया प्राणम् गृह्णामि प्राणमिति प्राणम् गृह्णामि प्रजाभ्योऽयम् प्रजाभ्य इति प्राजाभ्यः अयम् दक्षिणा विश्वकर्मा तस्य विश्वकर्मेति विश्वकर्मा तस्य मनो वैश्वकर्मणम् ग्रीष्मः वैश्वकर्मणमिति वैश्वकर्मणम् ग्रीष्मो मानसस्त्रिष्टुग्रीष्मी त्रिष्टुभ ऐडादन्तर्यामः अन्तर्याम इत्यन्तः यामः अन्तर्यामात् पञ्चदशः अन्तर्यामादित्यन्तः यामात् पञ्चदशात् पञ्चदश इति पञ्चदशः पञ्चदशात् बृहत् पञ्चदशादिति पञ्चदशात् बृहद्बृहतः बृहतो भरद्वाज ऋषिः प्रजापतिगृहीतया त्वया प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया मनो गृह्णामि प्रजाभ्योऽयम् प्रजाभ्य इति प्राजाभ्यः अयम् पश्चात् विश्वव्यथास्तस्य विश्वव्यथा इति विश्वव्यथाः तस्य चक्षुर्वैश्वव्यजसम् वर्षाणि वैश्वव्यजसमिति वैश्वव्यजसम् वर्षाणि चाक्षुषाणि जगति वारुषी जगत्या रक्षमृक्षमात्
पञ्चमात् शुक्रः शुक्रः शुक्रात् शुक्रात् सप्तदशः सप्तदशः सप्तदशात् सप्तदश इति सप्तदशः सप्तदशात् वैरूपम् सप्तदशादिति सप्तदशात् वैरूपम् वैरूपात् वैरूपात् विश्वामित्रः विश्वामित्र ऋषिः विश्वामित्र इति विश्वामित्रः ऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया चक्षुः चक्षुर्गृह्णामि गृह्णामि प्रजाभ्यः प्रजाभ्य इदम् प्रजाभ्य इति प्रजाभ्यः इदमुत्तरात् उत्तरात् सुवः उत्तरादित्युदुत्तरात् सुवस्तस्य तस्य श्रोत्रम् श्रोत्रगो सौवम् सौवगो शरद् शरच्छ्रौत्रे श्रौत्र्यनुष्टुप् अनुष्टुप् शारदी अनुष्टुमित्यनोस्तुप् शारद्यनुष्टुभः अनुष्टुभः स्वारम् अनुष्टुभ इत्यनोस्तुभः स्वारग्स्वारात् स्वारान्मध्ये मन्थे मन्थिनः मन्थिन एकविकोशः एकविकोश एकविकोशात् एकविकोश इत्येकविकोशः एकविकोशात् वैराजम् एकविकोशादित्येकविकोशात् वैराजम् वैराजात् वैराजात् जमदग्निः जमदग्निर्ऋषिः ऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया श्रोत्रम् श्रोत्रम् गृह्णामि गृह्णामि प्रजाभ्यः प्रजाभ्य इयम् प्रजाभ्य इति प्रजाभ्यः इयमुपरि उपरि मतिः मतिस्तस्यै तस्यैवाग् वाङ्माति माति हेमन्तः हेमन्तो वात्स्यायनः वात्स्यायनः पङ्क्तिः पङ्क्तिर्हैमन्ती हैमन्ती पङ्क्त्यै पङ्क्त्यै निधनवत् निधनवन्निधनवतः निधनवदिति निधनवत् निधनवत आग्रयणः निधनवत इति निधनवतः आग्रयण आग्रयणात् आग्रयणात् तृणवत्रयस्त्रिकोशौ तृणवत्रयस्त्रिकोशौ तृणवत्रयस्त्रिकोशाभ्याम् तृणवत्रयस्त्रिकोशामिति तृणवत्रयस्त्रिकोशौ तृणवत्रयस्त्रिकोशाभ्याकोशात्मरैवते तृणवत्रयस्त्रिकोशाभ्यामिति तृणवत्रयस्त्रिकोशाभ्याम् शाक्वरैवते शाक्वरैवताभ्याम् शाक्वरैवते इति शाक्वरैवते शाक्वरैवताभ्याम् विश्वकर्मा शाक्वरैवताभ्यामिति शाक्वरैवताभ्याम् विश्वकर्म ऋषिः विश्वकर्मेति विश्वकर्मा ऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया वाचम् वाचम् गृह्णामि गृह्णामि प्रजाभ्यः प्रजाभ्य इति प्रजाभ्यः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय